अथ श्री सत्यसंध गुरुस्तोत्र सुवर्ण नवरत्न मालिका सुगुण भरित गात्रः सर्व दुर्वादि जैत्रः सरसिज समनेत्रः साधित ब्रह्म सूत्रः सुजन वनज मित्रः सत्यबोधार्य पुत्रः सजयति बुध मित्रः सत्यसंधः पवित्रः श्रित बुध जन रक्ष श्रीश सेवादि दक्षः स्वमत विजित पक्ष सौव मुद्रादि दीक्षः कृतकुजन सुशिक्ष कामिनां कल्पवृक्षः सजयति शुभवीक्षः सत्यसंधाख्य मोक्षः क्षितिसुरगणजुष्टः क्षीणपापाद्यनिष्टः क्षपितसुजनकष्टः क्षोभिताद्वैतदुष्टः स्वजनभजनतुष्टः सर्वसम्पद्विशिष्टः सजयति हरिनिष्ठः सत्यसंधो वरिष्ठः सुजन विनुतलीलः शोभनाचारशीलः समरघुपतिलोलः शुद्धकाषाय चेलः स्वभवजलधिकूलः सानुकम्पालवालः सजयति गुणशीलः सत्यसंधार्यपालः जपितविमलवर्णः सत्कथादत्तकर्णः तुलिततृणसुवर्णस्तापसत्वादिपूर्णः वितरणजितकर्णः श्रीशसेवासुपर्णः सजयति गुणपूर्णः सत्यसंधोऽवतीर्णः सकलविबुधतोषः शान्तरागादिदोषः शमलहरसुवेशः शास्त्रसेवाभिलाषः श्रितनिजजनतोषः शब्दशास्त्रेऽप्यशेषः सजयति गुणभूषः सत्यसंधार्य एषः प्रकृतिविजितसर्वः पण्डितार्येष्वखर्वः परिहृतरिपुगर्वः पञ्चनारा च शर्वः परमभजकपूर्वः पापतूलव्रजौर्वः सदिशतु सुमतीर्वः सत्यसंधो महार्हः सुतपसि बहुधैर्यस्वार्थवादैरवार्यः कलुषतिमिरसूर्यः कल्पितात्मीयकार्यः प्रथितविविधचर्यः सत्यबोधप्रियार्यः सजयति गुरुवर्यः सत्यसंधोऽस्मदार्यः प्रकटितहरिरूपः प्रज्वलज्ञानदीपः प्रशमितभवतापः प्रज्वलत्पुष्पचापः स्वजनकलुषलोपः सर्वगेयप्रतापः सजयति जितकोपः सत्यसंधार्यभूपः सत्यसंधगुणपूगगुम्फिताम् यः सुवर्णनवरत्नमालिकाम् भक्तिमान् वहति नित्यमभीष्टम् तस्य मंक्षुतनुते हरिरिष्टम् सत्यसंधगुरुस्तोत्रम् तदनुग्रहवाञ्छया कृतमानन्दतीर्थेन यलगुरुनिवासिना इति श्री आनन्दतीर्थाचार्य विरचिता श्री सत्यसंधगुरुस्तोत्र सुवर्णनवरत्नमालिका।